शतदूषणीस्थ श्री हयग्रीव स्तोत्रम्। श्रीमान् वेंकटनाथार्यः कवितार्किक केसरी वेदांताचार्य वर्यो मे सन्निधत्ताम् सदा हृदि। समाहारसाम्नाम् प्रतिपदमृचाम् धाम यजुषाम् लयः प्रत्यूहानाम् लहरिवितर्बोधजलधेः कथादर्पक्षुभ्यत्कलिकथककोलाहलभवम् हरत्वन्तर्ध्वान्तम् हयवदनहेषाहलहलः। हयग्रीवसुधासिन्धुहर्षहेषारवोर्मयः जयन्ति वादवेलान्तक्षिप्तबाह्यकुदृष्टयः। सम्प्रज्ञातस्थितिमधिगते निर्विकल्पे समाधौ शान्तावद्यं स्तिमितबहुलानन्दसन्दोहमन्तः। यत्तद्ब्रह्म स्फुरति यमिनाम् पूर्णषाड्गुण्यरूपम् सा मे नित्यम् हृदि हयमुखी देवता सन्निधत्ताम्। यदात्मानो वेदा यदनुगुणवर्णाकृतिजुषः प्रमाणम् यत्रैते नियतमपरिच्छेद्य विभवे। य एषा माहर्ता दनुजमथनो वाजिवदनः स मे देव श्रीमान् विदलयतु सम्मोहमखिलम्। अबाधादध्यक्ष प्रभृतिमिति वर्गेष्वधृतम् शरीरम् यस्येदम् जगदखिलमन्तर्यमयितुः स मे तर्कैरेतैर्निजविभवलुण्ठाकमथनैः। प्रसीदत्वासीदन्निगमशतसीमा हयमुखः अज्ञानसन्तमसमाश्रयणोन्मुखानाम् संविद्प्रदीपमहसा सहसा निरुन्धन् विद्यास्वयंवरपतिर्व्यपहन्त्वविद्याम्। सर्वानुभूः स भगवान् पुरुषोत्तमो नः। विदितमनुवदन्तो विश्वमेतद्यथावत् विदधति निगमान्ताः केवलम् यन्मयत्वम्। अविदितबहुभूमा नित्यमन्तर्विधत्ताम् हयवरवदनोऽसौ सन्निधिः सन्निधिम् नः। हयमुखमुखैस्तत्तद्रूपैरकर्मविनिर्मितैः उपदिशति यस्तथ्यम् पथ्यम् सतामवसीदताम्। जननपदवी याता यातश्रमापहराम् धियम् जनयतु स मे देव श्रीमान् धनञ्जयसारथिः। नमस्त्रेधा विभक्तानामात्मनामन्तरात्मने ब्रह्मणे हयवक्त्राय बन्धमोक्षैकहेतवे। य एको दुर्लङ्घ्य त्रिगुणनिजमाया निगलितैः विचित्रैः क्षेत्रज्ञैर्विहरति सरोजा सहचरः। जगत्सर्गक्षेमक्षपणपरिकर्मेण महिमा दयालुर्देवोऽसौ तुरगवदनस्तारयतु नः। अनन्यानाम् पुंसाम् अनवधिकभक्तिस्थितिजुषाम् अविद्याध्वंसो यच्चरणवरिवस्यापरिणतेः तदेकम् सत्संवित्सुखमवधिदूरीकृतगुणम् हताशेषावद्यम् हयवदनमीडीमहिमः। हताशेषक्लेशा निरवधिमहानन्दधनिनो वयम् भूयास्मेति स्थिरमनघवर्त्मन्यधिकृताः। अनाघ्रातद्वन्द्वा हयमुखपदद्वन्द्वरुचयः स्वदन्ताम् मे सन्तश्रुतिजलधिमुष्टिन्धय धियः। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय